श्रीपार्थसारथ्यवेशम् पीतवस्त्रादिभूषम् भजे भक्तपोषम् श्रीपार्थसारथ्यवेशम् श्रीकैरविन्यासुतीरे पद्मनेत्रम् पवित्रम् पुरारेः सुमित्रम् चन्द्राभवक्त्रम् सुतोत्रम् रुक्मिणी सत्यभामा समाश्लिष्टगात्रम् श्रीपार्थसारथ्यवेशम् पीतवस्त्रादिभूषम् भजे भक्तपोषम् श्रीपार्थसारथ्यवेशम् भीष्मादिबाणक्षदास्यम् भुक्तिमुक्त्यैकलाभाय भक्तैरुपास्यम् भक्तार्तिहारिस्थिराख्यम् पार्थवात्सल्यसम्प्राप्तदौत्यादिदास्यम् श्रीपार्थसारथ्यवेशम् पीतवस्त्रादिभूषम् भजे भक्तपोषम् श्रीपार्थसारथ्यवेशम् लोकावनायात्तशीलम् पूजितानेकदेवेन्द्रलोकैकपालम् श्रीदेवकी पुण्यबालम् आहृतानेकगोपीसुवर्णाभचेलम् श्रीपार्थसारथ्यवेशम् पीतवस्त्रादिभूषम् भजे भक्तपोषम् श्रीपार्थसारथ्यवेशम् बाहुद्वयोपेतदेहम् पाञ्चजन्याङ्कशङ्खस्फुरद्दक्षबाहुम् श्रीगारुडस्वीयवाहम् पुत्रपौत्रादिसम्पूर्णदिव्यस्वगेहम् श्रीपार्थसारथ्यवेशम् पीतवस्त्रादिभूषम् भजे भक्तपोषम् श्रीपार्थसारथ्यवेशम् वामे करे चारुचक्रम् वारणेन्द्रार्थसञ्चिह्न संशप्तनक्रम् कारुण्यसम्पूर्णनेत्रम् स्वीयसौन्दर्यसम्पूर्णकामाख्यपुत्रम् श्रीपार्थसारथ्यवेशम् पीतवस्त्रादिभूषम् भजे भक्तपोषम् श्रीपार्थसारथ्यवेशम् श्रीलक्ष्मीनृसिंहाद्युपेतम् श्रीरङ्गनाथेन देवेन नित्यम् समेतम् भक्तैः सदा साधुगीतम् स्वीयभक्ताय पार्थाय सम्प्रोक्तगीतम् श्रीपार्थसारथ्यवेशम् पीतवस्त्रादिभूषम् भजे भक्तपोषम् श्रीपार्थसारथ्यवेशम् भक्त्याम् कृतस्तोत्ररत्नम् दीक्षितानन्तरामेण सर्वार्थसिद्ध्यै नित्यम् पठेद्यतिशायै वासुदेवप्रसादो भवेदेव तस्य श्रीपार्थसारथ्यवेशम् पीतवस्त्रादिभूषम् भजे भक्तपोषम् श्रीपार्थसारथ्यवेशम्